नंबर 8. श्री कल्याण मंदिर स्तोत्र. कल्याण मंदिर मुदारम अवध्य भेदी भीताभय प्रदमनिंद मंगगी पदम संसार सागर निमज्जद शेष जंतु पोताय मानम अभिनम्य जिनेश्वरस्य यस्य स्वयं सुरगुरुर्गरिर्माम्बुराशेः स्तोत्रं सुविस्तृतमतीर्ण विभुर्विधातुं तीर्थेश्वरस्य कमठस्य यदुमकेतो स्त्यस्याहमेष किल संस्तवनं करिष्ये सामान्यतोऽपि तव वर्णयितुं स्वरूपं स्मादृशः कथमदिश भवेन्तदिशः दृष्टोऽपि कौशिकशिशुर्यदि वा दिव्यान्धो रूपं प्रपरुयपि किं किल धर्मरश्मेः मोहक्षयादनुभवन्नपि नाथ मर्त्यो नूनं गुणान् गणयितुं न तव क्षमेत् कल्पान्तवान्तपयस्य प्रगटोऽपि यस्मान् मियेत केन जलधेर्ननु रत्नराशिः अभ्युदयस्तोमि तव नाथ जडाशयोऽपि कर्तुं स्तवं लसदसङ्ख्यगुणाकरस्य बालोऽपि किं न निजबाहुयुगं वितत्य विस्तीर्णतां कथयति स्वदीयाम्बुराशेः ये योगिनापि न यान्ति गुणास्त्यवेश वक्तुं कथं भवति तेषु ममावकाशः जाता तदेवमसमीक्षित कारितेयं जल्पन्ति वा निजगिराननुपक्षिणोऽपि आस्तां चिन्त्यं महिमाजिन संस्तवस्ते नामापि पाति भवतो जगन्ति तीव्रातपोरुतपान्थजनान् निदाघे प्रीणाति पद्मसरसः सरसो नीलोऽपि रुद्रिणी त्वयि विभो शिथिल भवन्ति जन्तोः क्षणेन निबिडा अपि कर्मबन्धः सद्यो भुजङ्गम मया इव मध्यभागं भाग्यते वनशिखण्डिनी चन्दनस्य मुच्यन्तेव मनुजः सहसा जिनेन्द्र रौद्रे रूपद्रवक्षतैस्त्यवि वीक्षितेऽपि गोस्वामिनि स्फुरित तेजसि दृष्टमात्रे चौरेरिवाशु पशवः प्रलपायमानेः त्वं तारको जिन कथं भविनां त एव त्वामुद्वहन्ति हृदयेन यदुत्तरन्तः यद्वा धृतिस्तरति यज्जलमेष नूनम् अन्तर्गतस्य मरुतः स किलानुभावः यस्मिन् हरप्रभूतयोऽपि ऋतप्रभावः सोऽपि त्वया रतिपतिः क्षपितः क्षणेन विद्यापिता हुतभुजः पयसातयेन पीतं न कि तदपि दुर्धरवाडवेन स्वानिन्नल्पगरीणामणपि प्रपन्नास्त्वां जनन्त्वः कथमहो हृदये दधानः जन्मोदधिं लघुतरन्त्यति लाघवेन चिन्त्यो न हन्त महन्तां यदि वा प्रभावः क्रोधस्त्वया यदि विभो प्रथमं निरस्तो ध्वस्तास्तदा वत कथं किल कर्मचौराः श्लोषत्यमुन्न यदि वा शिशिरापि लोके नीलद्रुमाणि विपिनानि न किं हिमानि त्वां योगिनो जिन सदा परमात्मरूपं वेशयन्ति हृदयाम्बुजकोशदेशे पुतस्य निर्मलरुचे हृदयैर्वा किमनस्य ददक्षस्य सम्भवि पदं ननु कर्णिकायाः ध्यानाञ्जिनेश भवतो भविनः क्षणेन देहं विहाय परमात्मदशां व्रजन्ति तिर्वानलादुपलभावमपास्य लोके चामी करत्वम चिरादिव धातुभेदाः अन्तः सदैव जिनयस्य विभाव्यस्य त्वं भव्येः कथं तदपि नाशयसे शरीरम् एतस्त्वरूपमथ मध्य विवर्तिनो हि यद्विग्रह पशमयन्ति महानुभावाः आत्मा मनीषिशिभिरयं त्वद्भेदबुद्ध्या ध्यातो जिनेन्द्र भवत्य भवत्प्रभावः पानीयमत्यमृतमित्यनु चिन्त्यमानं किं नामनो विषविकारमपाकरोति त्वामेव विततमस परवादिनोऽपि नूनं विभो हरिहरादिधिया प्रपन्नः किं काचकामलिभिरीशसितोऽपि शङ्खो नो गृह्यन्ते विविधवर्णविपर्ययेन धर्मोपदेशसमये सविधानुभावादास्तां जनो भवति ते तरुरप्यशोकः अभ्युदगते जिनपतोः समहिरुहोऽपि किं वा विबोधमुपयाति न जीवलोकोः चित्रं विभो कथम वाङ्मुखवृत्तमेव विश्वक पपयति
नित्य विरला सुरपुष्पवृष्टिः तद्वगोचरे सुमनसां यदि वा मुनीश गच्छन्ति नूनमदेव हि बन्धनानि स्थाने गभीरहृदयो दधिभंसंभयाः पीयूषतः तव गिरः समुदीरयन्ति पीत्वा यतः परमसम्बन्धसङ्गभाजो भव्या व्रजन्ति तरसाप्य जरामरत्वम् स्वामिनः सुदूरमवनम्य समुत्मतननो मन्ये वदन्ति शुचयः सुरचामरौघाः यस्मै नतिं विदगते मुनिपुङ्गवाय ते नूनमूर्ध्वगतयः खलु शुद्धभावाः शाम्यं गभीरगिरमुज्ज्वल हेमरत्न सिंहासनस्थमीय भव्यशिखण्डिन स्वाम आलोकयन्ति रभसेन नदन्तमुच्चे स्वामी कराद्भि शिरसिव नवाम्बुवाहम् उद्गतच्छत्ता तव क्षितिद्युतिमण्डलेन लुप्तच्छद छ वीरशोक न तरुन्भ्रभुव सान्निध्यतोऽपि यदि वा तव वितराग निरागतां व्रजन्ति को न सचेन नोऽपि भो भो प्रमादवधूय भजध्वमेन मागत्य निवृत्तिपुरीं प्रति सार्थवाहम् एतन्निवेदयति देव जगत्त्रयय मन्ये नदन्न भिन्नभः सुरदुन्दुभिस्ते उद्योतितेषु भवता भुवनेषु नाथ तारान्वितो विधुरयं विहताधिकारः मुक्ता कलापकलितोच्छवसितातपत्र व्याज्यात् त्रिधा धृततनुर्ध्रुवं म्युभन्तेः स्वेन प्रपूरित जगत्त्रयपिण्डितेन कान्ति प्रताप यशसामिव सञ्चयेन माणिक्य हेम रजत प्रविनिर्मितेन सालत्रयेन भगवन्न भितो विभासि दिव्यस्त्रजोजिन नमत्रिदशाधिपानां सृज्य रत्नरचितानापि मौलिबन्धान पादौ श्रयन्ति भवतो यदि वा परत्र त्वं संगमे सुमनसो न रमन्त एव त्वं नाथ जन्म जलधेवि परां मुरोऽपि यत्तारयस्य समतो निजपृष्ठलग्नान् युक्तं हि पार्थिव निपस्य सतस्त्यवैव चित्रं विभो यदसि कर्म विपानकशून्यः विश्वेश्वरोऽपि जनपालक दुर्गस्तवं किं वाक्षर प्रकृतिरप्यलिस्त्वमीश अज्ञानवत्यपि सदैव कथञ्चिदेव ज्ञानं त्वयि स्फुरति विश्वविकासहेतु प्राग्भार समृद्ध नभासि रञ्जासि रोषादुत्थापितानि कमठेन शटेन यानि छायापिस्तैस्तव नाथ हतो हताशुग्रस्तस्त्वमिभिरयमेव परं दुरात्मा यदगर्ज दुर्जित घनौघमद भ्रमिभं भ्रश्चत्यडिल्ल मुसल मांसल घोरधारं दैत्येन मुक्तमथ दुस्तरवारि दद्रे तेनैव तस्य जिन दुस्तरवारि कृत्यं धस्त्योद्रकेशं विकृताकृतिमर्त्य मुण्ड प्रालम्ब भृदः भयद्वक्त्र विनिर्यन्दङ्गिः प्रेतव्रजः प्रतिभवन्तमपिरितो यः सोऽस्याभवत् प्रतिभवं भव दुःखहेतुः धन्यास्तेव भुवनाधिप ये त्रिसन्ध्य माराधयन्ति विधिवत विधूनानुकृताः भक्त्योल्लसत्पुलकः पक्ष्मल देहदेशाः पादद्वयं तव विभो भुवि जन्म भाजः अस्मिन् पार भवभारिनिधो मुनीश मन्येन मे श्रवण गोचरतां गतोऽसि आक्रणिते तु तव गोत्र पवित्र मन्त्रे किं वा विपद्विषधरे संविदं समेति जन्मान्तरेऽपि तव पादयुगं न देव मन्ये मया महितमिहितदान दक्षं तेनेह जन्मनि मुनीश पराभवानां जातो निकेतनमहं मथिताशयानां नुं न मोहतिमिरावृतलोचनेन पूर्वं विभो सकृदपि प्रविलोकितोऽसि मर्माविधो विदुरयन्ति हि मामनर्थाः प्रोद्यत्प्रबन्धगन्तयः कथमन्यतेथैः आकर्णीनोतोऽपि महितोऽपि निरीक्षोतोऽपि नूनं न चेतसि मया विधृतोऽसि भक्त्या जातोऽस्मि तेन जनबान्धव दुःखपात्रं यस्मात् प्रियः प्रतिफलन्ति न भावशून्यः त्वं नाथ दुःखी जनवत्सल हे शरण्य कारुण्य पुण्य वसते वशिनां वरेण्य भक्त्यानते मयि महेश दयां विधाय दुःखाङ्कुरोन्दलन तत्परतां विधेहि निस्संख्य सार शरणं शरण्यमासाद्य सादित्य ऋतु प्रतिथापदातं तत्
पाद पंकजमपि प्रणिधान वंद्योऽस्मि चेद भुवन पावन हा हतोऽस्मि देवेंद्र वंद्य विदिताखिल वस्तुसार संसार तारक विभो भुवनाधिनाथ त्रायस्व देव करुणारुद मां पुनीः सिदंत मध्य भयद वसन्नांबुराशेः यद्यस्ति नाथ भवन्त्रगीसुरोरुहाणां भक्तेः फलं किमपि सनन्ति सञ्चितायाः तन्मे त्वदेकशरणस्य शरण्य भूयाः स्वामी त्वमेव भुवन्नेत्र भवान्तरेऽपि इत्थं समाहितधियो जिनेन्द्र सान्द्रोल्लस पुलक कञ्चिकुताङ्गभाङ्गाः त्वद्बिम्ब निर्मल मुखाम्बुज बध्वलक्षा ये संस्तस्तं तव विभो रचयन्ति भव्याः जननयन कुमुदचन्द्र प्रभास्वराः स्वर्गसम्पदो भुक्त्वा ते विगलितमलनिचया अचिरान्मोक्षः प्रपद्यते।